ॐ श्री गणेशाय नमः। अथ श्री मंगल कवच विनियोगः। ॐ अस्य श्री मंगल कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः अंगारको देवता भौम पीडा परिहारार्थं जपे विनियोगः। ध्यानम् रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्री मंगलदेवार्पणमस्तु। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्री मंगलदेवार्पणमस्तु। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा
वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः
अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं
रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः।
य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा
वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः
अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं
रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु लोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमङ्गलदेवार्पणमस्तु।